आवाहयामि आसनं समर्पयामि नवरत्नखचित हेमसिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि उपचारिकस्नानं कन्याकुमारी धीमहि हिरण्यवर्णां हरिणीं सुवर्णरजस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषाणहम् अश्वपूर्वान्नवमस्तिनादप्रबोधिनीं श्रियं देवीं नमस्वये देवी तुदां नामोऽस्मितां हिरण्यप्राकारा आर्द्रां गलिन्दीं सुप्तां दर्पयन्तीं स्थितां मध्ववर्णां तामिगोपक्वये श्रियं चन्द्रां प्रभातां यथाज्वलन्तीं श्रियं लोके देवदुष्टामुधारां तां पद्मिनीमीमुद्धरणमहं प्रपद्ये लक्ष्मीरुमेणश्च तां त्वां वृणे आदित्यवर्णे वृक्षोदबिल्वः तस्य फलानि तपसामुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उभयतुमाहं देवजगत्कीर्तिश्च मणिना सह राधर्भूतोऽस्मृतं ददातु मे शिवानामलां ज्येष्ठामलक्ष्मीर्नादयाम्यहम् अभूतमदमुद्गञ्जा सर्वार्णं तुदमे गृहात् नन्दद्वारां नित्यपुष्टाङ्गरेशिने ईश्वरीयं सर्वं श्रीर्मे भजतु लक्ष्मीर्मे नश्वतु अनघर्ताममागोदिं वादः सत्यमधीमहि असूनागुं रूपमन्नस्वमयि श्रीश्रीरामचषः वर्तमेन प्रजाभूता महिषन्तमकर्धमात् श्रियं वादयमे कुले मातरं वर्धमानिनि आवसृतन्दुलिग्धां शैलेनवरमे गृहे निजदेवीर्मातरं श्रियं वादयमे कुले आर्द्रां विस्तरणीं विष्णुं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं आर्द्रां व्यक्करणीं वृष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः जातवेदो लक्ष्मीमर्वगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वाहा ज्ञेयं पुरुषाणहं यस्वचिः प्रयतो भूत्वान् पञ्चदशञ्च श्रीरामस्तदञ्जवेत् आनन्दः कर्तमश्चैव जिक्रियत इति विश्रुताः ऋषयस्त्रे श्रियपुत्रा श्रियं श्रीदेवी देवता पद्मानने पद्मभूरो पद्माक्षी पद्मसम्भवे त्वमान्वयस्य पद्माक्षेण सौख्यं लभाम्यहम् अश्वदाय जगोधाये धनधाये महाधने धनं मे दुषतां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यम् अस्वस्थाजातिकोर्धम् प्रजानाम् आयुष्मन्तं करोतु मां चन्द्राभालक्ष्मीवीथानां सूर्याभां जयमेश्वरीं चन्द्रसूर्याग्निसर्वाभां महालक्ष्मी उपास्महे धनमर्गिर्धनं वायुर्धनं सूर्योधनं वसुः
धनमिन्द्रो बृहस्पतिर्वरुणं धनमस्तुते हैनते यतोमं शिवदवृत्रः सोमन्दरस्य सोमिनोमष्टं ददातु सोमिनि नक्रोदरमात्सल्यं नलो भुवनातु भावतिः भवन्तु सत्तानां श्रीसो वक्रजपेक्षता वर्षं सदैव भावरिवोऽग्रस्य विद्युतः सोऽहं तु सर्वबीजान्यवब्रह्मत्वजोरिः पद्मप्रिये पद्मनि पद्महस्ते पद्मालये पद्मकराय दात्रे तत्त्वादवन्दं वनिसङ्गतिस्नायाता पद्मावितृष्णाविपुटिगणिते पद्मपुत्राय दात्रे वीरावतराभस्वर्णभर्णपिता शुक्रमस्त्वकधनदीया परस्मेर्बिन्दे गजेन्द्रे रुमणिखनखजिते स्वामिताहे मकुम्भये नित्यमुदा पद्महस्तां भववसतिग्रहे सर्वमाङ्गल्ययुक्तां लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गनामेश्वरीं राजीवोदलमस्तदेवो नितां लोकैकदीपां पुरां श्रीमन्महेन्द्रगङ्गाधरां वां त्रैलोक्यकुटुम्बिनीं सरसिजां मुन्दे मुकुन्दप्रियां सिद्धलक्ष्मीं मोक्षलक्ष्मीं जयलक्ष्मीं सरस्वती श्रीलक्ष्मी वरलक्ष्मी प्रसन्नमोदरोदा वरां वरोवार्तले मुद्रां करे वहन्तीं कमलासनस्तां भाराजकोटि पंडितां जनयत्रां वरेहमम्मां जगदीश्वरीं तां शरण्ये त्र्यम्बके देवी नारायणि नमोस्तुते మూడు కప్పులు वरुणान्तरिक्षं महित्वा उपस्थे देवी प्रतिपेक्षमन्नासमन्नाभ्यायाते आयङ्गो पुष्करत्रमेदशनं मातरं पुनः वितरं च प्रियं ध्रुवः सिद्धामविराजने वाक्पतङ्गाय शिश्रये रक्तशवहर्जुभिः अस्य प्राणादपानत्यन्तस्सर्दिरोचना वेक्षन्मयुषस्वः यद्वापरोपमन्युनाय जगच्च सुकल्पमध्ये दत्तवपुनस्तोते प्रजामति यत्ते मन्युपुरो तस्या पृथिवीमनुदत्मसे आदिष्टादिष्टे तद्देवावसवस्य समाभरन् मेधिनी देवी वसुन्धरा स्यात्पसुरा देवी वासवे ब्रह्मवचसपितॄणां स्तोत्रं दक्षुर्मनः देवे हिरण्यगर्भिणी देवे प्रसोदरे सदने सत्यायने सीता भगवती सावित्रीनो देवी मत्स्यङ्गे महोधरणी महोत्करिष्ठतो शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणे इन्द्रवत्ने व्याधिने सर्वजयः वायुमती जलशयने स्वयं धाराय सत्यं सोपरमेदने सोपरदत्तङ्गाय विष्णुभक्तिं महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमामि विच्युतवल्लभाम्